ओम श्री गणेशाय नमः। श्री सूर्य अष्टोत्तर शतनाम स्तोत्रम्। धौम्य उवाच सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्चित्तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वै वरुणो यमः वैद्युतो जाठराश्चाग्नि रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरो स्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्ष प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽसश्च जीमूतो जीविनोरिह भूताश्रयो भूतपतिः सर्वलोक नमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामिदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरिर्धूमकेतुर् आदिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। धौम्य उवाच सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्चित्तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वै वरुणो यमः वैद्युतो जाठराश्चाग्नि रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरो स्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्ष प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽसश्च जीमूतो जीविनोरिह भूताश्रयो भूतपतिः सर्वलोक नमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः
कामिदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादि शीघ्रगः प्राणधारकः धन्वन्तर्धूमकेतुर् आदिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। सौम्य उवाच सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इंद्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कंदो वै वरुणो यमः वैद्युतो जाठराश्चाग्नि रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कले सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरो स्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्ष प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽसश्च जीमूतो जीविनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामिदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादि शीघ्रगः प्राणधारकः धन्वन्तर्धूमकेतुर् आदिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। सौम्य उवाच सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इंद्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कंदो वै वरुणो यमः वैद्युतो जाठराश्चाग्नि रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कले सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरो स्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी
व्यक्ताव्यक्तः सनातनः कालाध्यक्ष प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽसश्च जीमूतो जीविनोरिह भूताश्रयो भूतपतिः सर्वलोक नमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामिदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरिर्धूमकेतुर् आदिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः सौम्य उवाच सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इंद्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कंदो वै वरुणो यमः वैद्युतो जाठराश्चाग्नि रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कले सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरो स्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्ष प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽसश्च जीमूतो जीविनोरिह भूताश्रयो भूतपतिः सर्वलोक नमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामिदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरिर्धूमकेतुर् आदिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः सौम्य उवाच सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इंद्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कंदो वै वरुणो यमः वैद्युतो जाठराश्चाग्नि
रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्ष प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽसश्च जीमूतो जीविनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामिदः सर्वतोमुखः जयो विशालो वरदः सर्वधातून्यसेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरिर्धूमकेतुर् आदिदेवोदितेः सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः सौम्य उवाच सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्चित्तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इंद्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वै वरुणो यमः वैद्युतो जाठराश्चाग्नि रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरोऽस्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्ष प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽसश्च जीमूतो जीविनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामिदः सर्वतोमुखः जयो विशालो वरदः सर्वधातून्यसेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरिर्धूमकेतुर् आदिदेवोदितेः सुतः द्वादशात्मा रविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः सौम्य उवाच सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः
पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इंद्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कंदो वै वरुणो यमः वैद्युतो जाठराश्चाग्निरैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरो स्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्ष प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽसश्च जीमूतो जीविनोरिह भूताश्रयो भूतपतिः सर्वलोक नमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामिदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तर्धूमकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः सौम्य उवाच सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इंद्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कंदो वै वरुणो यमः वैद्युतो जाठराश्चाग्निरैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरो स्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्ष प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽसश्च जीमूतो जीविनोरिह भूताश्रयो भूतपतिः सर्वलोक नमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामिदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तर्धूमकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं
मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। सौम्य उवाच सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इंद्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कंदो वै वरुणो यमः वैद्युतो जाठराश्चाग्नि रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरो स्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्ष प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽसश्च जीमूतो जीविनोरिह भूताश्रयो भूतपतिः सर्वलोक नमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामिदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरिर्धूमकेतुर् आदिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः। सौम्य उवाच सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गवस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इंद्रो विवस्वान् दीप्तांशुः शुचिः सौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कंदो वै वरुणो यमः वैद्युतो जाठराश्चाग्नि रैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तथा क्षणः संवत्सरकरो स्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्ष प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोऽसश्च जीमूतो जीविनोरिह भूताश्रयो भूतपतिः सर्वलोक नमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः
कामिदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादि शीघ्रगः प्राणधारकः धन्वन्तर्धूमकेतुर् आदिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयः करुणान्वितः श्रीसूर्यदेवार्पणमस्तु।